हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभाम्। ॐ ह्रीं नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभाम्। ॐ ह्रीं नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभाम्। ॐ ह्रीं नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभाम्। ॐ ह्रीं नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभाम्। ॐ ह्रीं नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभाम्। ॐ ह्रीं नमः। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभाम्। ॐ ह्रीं नमः।